ఆదిశంకరాచార్య విరచితం వివేక చూడామని యాభై రెండవ శ్లోకము నుండి యాభై ఏడవ శ్లోకం వరకు ధన్యోసితృసి పాలం త్వ విద్యా బంధముక్త బ్రహ్మీ భవితు రుణమోచనకర్త तू संति सूता दया बंध स्वस्मादन्यो करता तू स्वस्मा दंञ्जो न कष्चना मस्तकं न्यस्ता भारादे हे दुखा तो विना स्वेन न के नचित् पथ्यमौषधसेवा च क्रियते येन रोगिणा आरोग्यसिद्धिर्दृष्टा नान्यानुष्ठितकर्मणा वस्तुस्वरूपं स्फुटबोधचक्षुषा स्वेनैव वेद्यं न तु चन्द्रस्वरूपं निजचक्षुषैव जातव्यमन्यैरवगम्यते किम् अविद्यानामकर्मादि पाशबन्धं विमोचितुं कः शक्नुयाद्विनात्मानं कल्पकोटिशतैरपि